अष्टाङ्गहृदयं सूत्रस्थानं षष्ठोऽध्यायः। अन्नस्वरूपविज्ञानीयः। अथातोऽन्नस्वरूपविज्ञानीयमध्यायं व्याख्यास्यामः इति स्माहुरात्रेयादयो महर्षयः। अथ शूकधान्यवर्गः। रक्तो महान् सकलमस्तूर्णकः शकुनाहृतः, सारामुखो दीर्घशूको रौद्रशूकः सुगन्धिकः, पुण्ड्रः पाण्डुः पुण्डरीकः प्रमोदो गौरसारिवौ, काञ्चनो महिषः शूको दूषकः कुसुमाण्डकः, लाङ्गला लोहवालाख्यः कर्दमाः शीतभीरुकाः, पतङ्गास्तपनीयाश्च ये चान्ये शालयः शुभाः, स्वादुपाकरसः स्निग्धा वृष्या बद्धाल्पवर्चसः, कषायानुरसाः पथ्या लघवो मूत्रला हिमाः, शूकजेषु वरस्तत्र रक्तस्तृष्णात्रिदोषः, महांस्तमनुकलमस्तै चाप्यनुततः परे, यवका हायनाः पांसु बाष्पनैषधकादयः, स्वादूष्णा गुरवः स्निग्धाः पाकेम्लाः श्लेष्मपित्तलाः, सृष्टमूत्रपुरीषाश्च पूर्वं च निन्दिताः, स्निग्धोग्राही लघुः स्वादुस्त्रिदोषघ्नः स्थिरो हिमः, षष्टिको व्रीहिषु श्रेष्ठो गौरश्चासितगौरतः, ततः क्रमान् महाव्रीहि कृष्णव्रीहिजतुमुखाः, कुक्कुटाण्डकलावाख्य पारावतकशूकराः, वरकोद्दालकोज्ज्वालचीनशारददर्दुराः, गन्धनाः कुरुविन्दाश्च गुणैरल्पान्तराः स्मृताः, स्वादुरम्लविपाकोऽन्यो व्रीहिः पित्तकरो गुरुः, बहुमूत्रपुरीषोष्मा त्रिदोषस्त्वेव पाटलः, कङ्गुकोद्रवनीवार श्यामाकादिहिमल्लघु, तृणधान्यं पवनकृल्लेखनं कफपित्तहृत्, भग्नसन्धानकृत्तत्र प्रियङ्गुर्बृहणि गुरुः, कोरदूषः परङ्ग्राही स्पर्शे शीतो विषापहः, रूक्षः शीतो गुरुः स्वादुः सरो विड्वातकृद्यवः, वृषः स्थैर्यकरो मूत्रमेदः पित्तकफाञ्जयेत्, पीनसश्वासकासोरुस्तम्भकण्ठत्वगामयान्, न्यूनो यवादनुयवः रूक्षोष्णो वंशजो यवः, वृषः शीतो गुरुः स्निग्धो जीवनो वातपित्तः, सन्धानकारी मधुरो गोधूमः स्थैर्यकृत्सरः, पथ्यानन्दी मुखी शीता कषायमधुरा लघुः इति शूकधान्यवर्गः। अथ शिम्बीधान्यवर्गः। मुद्गाढकी मसूरादि शिम्बीधान्यं विबन्धकृत्, कषायं स्वादुसङ्ग्राहि कटुपाकं हिमल्लघु, मेदः श्लेष्मास्रपित्तेषु हितल्लेपोपसेकयोः, वरोत्रमुद्गोल्पचलः कलायस्त्वतिवातलः, राजमाशो नीलकरो रूक्षो बहुशकृद्गुरुः, उष्णाः कुलत्थाः पाकेम्लाः शुक्राश्मश्वासपीनसान्, कासार्षः कफवातांश्च घ्नन्ति पित्तास्रदाः परम्, निष्पावो वातपित्तास्रस्तन्यमूत्रकरो गुरुः, सरो विदाही दृक्शुक्र कफशोफविषापहः, माषः स्निग्धो बलश्लेष्म मलपित्तकरः सरः, गुरुष्णो निलहा स्वादुः शुक्रवृद्धिविरेककृत्, फलानि माषवद्विद्यात् काकाण्डोलात्मगुप्तयोः, उष्णस्त्वच्चो हिमः स्पर्शे केश्यो बल्यस्तिलो गुरुः, अल्पमूत्रः कटुः पाके मेधाग्निकफपित्तकृत्, स्निग्धो मा स्वादुतिक्तोष्णा कफपित्तकरी गुरुः, दृक्शुक्रहृत्कटुः पाके तद्वद्बीजं कुसुम्भजम्, माशोऽत्र सर्वेष्ववरो यवकः शूकजेषु च, नवन्धान्यमभिषन्धि लघुसंवत्सरोषितम्, शीघ्रजन्म तथा सूप्यन्निस्तुषं युक्तिभर्जितम् इति शिम्बीधान्यवर्गः। अथ कृतान्नवर्गः। मण्डपेया विलेपीनामोदनस्य च लाघवं,
यथा पूर्वं शिवस्तत्र मण्डो वातानुलोमनः तृड्ग्लानि दोषशेषघ्नः पाचनो धातुसाम्यकृत् स्रोतो मार्दवकृत् स्वेदी सन्दुक्षयति चानलम् क्षुत्तृष्णा ग्लानिदौर्बल्य कुक्षिरोगज्वरापहा मलानुलोमनी पथ्या पेयादीपनपाचनी विलेपी ग्राहिणी हृद्या तृष्णाग्निदीपनी हिता व्रणाक्षिरोगसंशुद्ध दुर्बलस्नेहपायिनाम् सुधौतः प्रसृतस्विन्नोत्यक्तोष्माचौदनो लघुः यश्चाग्नेयौषधक्वाथ साधितो भृष्टतण्डुलः विपरीतो गुरुः क्षीरमांसाद्यैर्यश्च साधितः इति द्रव्यक्रियायोगमानाद्यैः सर्वमादिशेत् ब्रूहणः प्रीणनो वृषश्चक्षुष्यो व्रणहां रसः मौद्गस्तु पथ्यः संशुद्ध व्रणकण्ठाक्षिरोगिणाम् वातानुलोमी कौलत्थो गुल्मतूनी प्रतूनिजित् तिलपिण्याकविकृतिः शुष्कशाकं विरूढकं षण्डाकीवटकं दृघ्नं दोषलं ग्लपनं गुरु रसाला ब्रूहणी वृष्या स्निग्धाबल्या रुचिप्रदा श्रमक्षुत्रुट्क्लमहरं पानकं प्रीणनं गुरु विष्टम्भिमूत्रलं हृद्यं यथा द्रव्यगुणञ्च तत् लाजास्तृच्छर्द्यति सारमेहमेदः कफच्छिदः कासपित्तोपशमना दीपना लघवो हिमाः पृथुका गुरवो बल्याः कफविष्टम्भकारिणः धानाविष्टम्भिनी रूक्षा तर्पणी लेखनी गुरुः सक्तवो लघवः क्षुत्रुट्श्रमनेत्रामयव्रणान् घ्नन्ति सन्तर्पणाः पानात् सद्य एव बलप्रदाः नोदकान्तरितान् न द्विर्न निशायान् न केवलान् न भुक्त्वा न द्विजैश्छित्त्वा सक्तूनद्यान्न वा बहून् पिण्याको ग्लपनो रूक्षो विष्टम्भी दृष्टिदूषणः वेसवारो गुरुः स्निग्धो बलोपचयवर्धनः मुद्गादिजास्तु गुरवो यथा द्रव्यगुणानुगाः कुकूलकर्परभ्राष्ट्रकन्द्वङ्गारविपाचितान् एकयोनील्लघून् विद्यादपूपानुत्तरोत्तरम् इति कृतान्नवर्गः अथ मांसवर्गः हरिणेन कुरङ्गर्क्षगोकर्णमृगमातृकाः शशशम्बरचारुष्कशरभाद्या मृगाः स्मृताः लाववार्तिकवर्तीररक्तवर्त्मककुक्कुभाः कपिञ्जलोपचक्राख्यचकोरकुरुबाहवः वर्तको वर्तिका चैव तित्तिरिः क्रकरः शिखी ताम्रचूडाख्यबकर गोनर्दगिरिवर्तिकाः तथा शारपदेन्द्राभ वरटाद्याश्च विष्किराः जीवैजीवकदात्यूह भृङ्गाह्व शुकसारिकाः लट्वाकोकिलहारीत कपोतचटकादयः प्रतुदाः भेकगोधाहिश्वाविदाद्या बिलेशयाः गोखराश्वतरोष्ट्राश्वद्वीपिसिंहर्क्षवानराः मार्जारमूषकव्याघ्र वृकबभ्रुतरक्षवः लोपाकजम्बुकश्येन चाशवान्तादवायसाः शशघ्निभासकुरर गृध्रोलूककुलिङ्गकाः धूमिका मधुहा चेति प्रसहा मृगपक्षिणः वराहमहिषन्यङ्कुरुरोहितवारणाः सृमरश्चमरः खड्गो गवयश्च महामृगाः हंससारसकादम्बवककारण्डवप्लवाः बलाकोत्क्रोशचक्राहुः मद्गुक्रौञ्चादयोपचराः मत्स्यारोहितपाठीनकूर्मकुम्भीरकर्कटाः शुक्तिशङ्खोद्रशम्बूकशफरीवर्मिचन्द्रिकाः चुलूकी नक्रमकरशिशुमारतिमिङ्गिलाः राजीचिलिचिमाद्याश्च मांसमित्याहुरष्टधा मृग्यं वैष्किरिकं च प्रातुदं च बिलेशयं प्रासहं च महामृग्यमप्चरं मात्स्यमष्टधा योनिष्वजावि व्यामिश्रगोचरद्वादनिश्चिते आद्यान्त्या जाङ्गलानूपा
मध्यौ साधारणौ स्मृतौ तत्र बद्धमलाः शीता लघवो जाङ्गलाहिताः पित्तोत्तरे वातमध्ये सन्निपाते कफानुगे दीपनः कटुकः पाके ग्राही रूक्षो हिमः शशः ईषदुष्णगुरुस्निग्धा ब्रूहणा वर्तकादयः तित्तिरिस्तेष्वपि वरो मेधाग्निबलशुक्रकृत् ग्राही वर्ण्यो नीलोद्रिक्त सन्निपातहरः परं नातिपथ्यः शिखीपथ्यः श्रोत्रस्वरवयोद्दशाम् तद्वच्च कुक्कुटो वृषः ग्राम्यस्तु श्लेष्मलो गुरुः मेधानलकरा हृद्याः क्रकराः सोपचक्रकाः गुरुः सलवणः काणकपोतः सर्वदोषकृत् चटकाः श्लेष्मलाः स्निग्धा वातघ्नाः शुक्रलाः परम् गुरूष्णस्निग्धमधुरा वर्गाश्चातो यथोत्तरं मूत्रशुक्रकृतो बल्या वातघ्नाः कफपित्तलाः शीता महामृगास्तेषु क्रव्यादप्रसहाः पुनः लवणानुरसाः पाके कटुका मांसवर्धनाः जीर्णार्शो ग्रहणी दोष शोषार्तानां परं हिताः नातिशीतगुरुस्निग्धं मांसमाजमदोषलं शरीरधातुसामान्यादनभिषन्दिब्रूहणं विपरीतमतो ज्ञेयमाविकं ब्रूहणन्तु तत् शुष्ककासश्रमात्यग्निविषमज्वरपीनसान् कार्श्यं केवलवातांश्च गोमांसं सन्नियच्छति उष्णो गरीयान् महिषः स्वप्नदार्ढ्यबृहत्वकृत् तद्वद्वराहः श्रमः रुचिशुक्रबलप्रदः मत्स्याः परं कफकराः चिलिचीमस्त्रिदोषकृत् लावरोहितगोधैणाः स्वे स्वे वर्गे वराः परं मांसं सद्यो हतं शुद्धं वयस्थं च भजेत् त्यजेत् मृतं कृशं वृषं मेद्यं व्याधिवारिविषैर्हतं पुंस्त्रियोः पूर्वपश्चार्धे गुरुणी गर्भिणी गुरुः लघुर्योषिच्चतुष्पात्सु विहङ्गेषु पुनः पुमान् शिरःस्कन्धोरुपृष्ठस्य कट्याः सख्नोश्च गौरवं तथामपक्वाशययोर्यथा पूर्वं विनिर्दिशेत् शोणितप्रभृतीनां च धातूनामुत्तरोत्तरं मांसात् गरीयो वृषण मेढ्रवृक्कयकृद्गुदम् इति मांसवर्गः अथ शाकवर्गः शाकं पाठाशठी सूषा सुनिषण्ण सतीनजं त्रिदोषघ्नल्लघुग्राही स राजक्षववास्तुकम् सुनिषण्णोऽग्निकृद्वृष्यस्तेषु राजक्षवः परं ग्रहण्यर्षो विकारघ्नः वर्चो भेदितु वास्तुकम् हन्ति दोषत्रयं कुष्ठं वृष्या सोष्णा रसायनी काकमाची सरास्वर्या चाङ्गेर्यम्लाग्निदीपनी ग्रहण्यर्षो निलश्लेष्म हितोष्णा ग्राहिणी लघुः पटोलसप्तलारिष्ट शार्ङ्गेष्टावल्गुजामृताः वेत्राग्रबृहती वासा कुतिली तिलपर्णिकाः मण्डूकपर्णिकर्कोटकारवेल्लकपर्पटाः नाडीकलाय गोजिह्वा वार्ताकं वनतिक्तकं करीरङ्कुलकन्नन्दी कुचैलाशकुलादनी कटिल्लं केम्बुकं शीतं सकोशातककर्कशं तिक्तं पाके कटुग्राहि वातलं कफपित्तजित् हृद्यं पटोलं कृमिनुत्स्वादुपाकं रुचिप्रदं पित्तलं दीपनं भेदि वातघ्नं बृहती द्वयं वृषन्तु वमिकासघ्नं रक्तपित्तहरं परं कारवेल्लं सकटुकं दीपनं कफजित्परं वार्ताकं कटुतिक्तोष्णं मधुरं कफवातजित् सक्षारमग्निजननं हृद्यं रुच्यमपित्तलं करीरमाध्मानकरं कषायं स्वादुतिक्तकं कोशातकावल्गुजकौ भेदिनावग्निदीपनौ
तण्डुलीयो हिमोरूक्षः स्वादुपाकरसो लघुः मदपित्तविषास्रघ्नः मुञ्जातं वातपित्तजित् स्निग्धं शीतं गुरुस्वादु बृंहणं शुक्रकृत्परं गुर्वीसरातु पालङ्क्या मदग्नी चाप्युपोदका पालङ्क्यावत् स्मृतश्चैचुः स तु सङ्ग्रहणात्मकः विदारी वातपित्तग्नी मूत्रला स्वादुशीतला जीवनी बृंहणी कण्ठ्या गुर्वी वृषा रसायनम् चक्षुषा सर्वदोषघ्नी जीवन्ती मधुरा हिमा कूष्माण्डतुम्बकालिङ्ग कर्कारवेर्वारुतिण्डिशं तथा त्रपुसचीनाक चिर्भटं कफवातकृत् भेदिविष्टम्भ्यभिषन्धि स्वादुपाकरसं गुरु वल्लीफलानां प्रवरं कूष्माण्डं वातपित्तजित् बस्तिशुद्धिकरं वृषं त्रपुसन्त्वतिमूत्रलम् तुम्बं रूक्षतरं ग्राहि कालिङ्गैर्वारुचिर्भटं बालं पित्तहरं शीतं विद्यात् पक्वमतोऽन्यथा शीर्णवृन्तं सक्षारं पित्तलं कफवातजित् रोचनं दीपनं हृद्यमष्ठीलानाहनुल्लघु मृणालबिसशालूककुमुदोत्पलकन्दकं नन्दीमाशककेलूटशृङ्गाटककसेरुकं क्रौञ्चादनं कलोड्यै च रूक्षं ग्राहि हिमं गुरु कलम्बनालिकामार्षकुटिञ्जरकुतुम्बकं चिल्लीलट्वाकलोणीका कुरूटकगवेधुकं जीवन्तझुञ्झवेडगज यवशाकसुवर्चलाः आलुकानि च सर्वाणि तथा सूप्यानि लक्ष्मणम् स्वादुरूक्षं सलवणं वातश्लेष्मकरं गुरु शीतलं सृष्टविन्मूत्रं प्रायो विष्टभ्य जीर्यति स्विन्नन्निष्पीडितरसं स्नेहाढ्यन्नातिदोषलं लघुपत्रा तु या चिल्ली सा वास्तुकसमा मता तर्कारी वरुणं स्वादु सतिक्तं कफवातजित् वर्षाभ्वौ कालशाकै च सक्षारं कटुतिक्तकं दीपनं भेदनं हन्ति गरशोफकफानिलान् दीपनाः कफवातघ्नाश्चिरिबिल्वाङ्कुराः सराः शतावर्यङ्कुरास्तिक्ता वृषा दोषत्रयापहाः रूक्षो वंशकरीरस्तु विदाहि वातपित्तलः पत्तूरो दीपनस्तिक्तः प्लीहार्षः कफवातजित् कृमिकासकफोत्क्लेदान् कासमर्दो जयेत्सरः रूक्षोष्णमम्लं कौसुम्भं गुरुपित्तकरं सरं गुरूष्णं सार्षपं बद्धविन्मूत्रं सर्वदोषकृत् यद्बालमव्यक्तरसं किञ्चित् क्षारं सतिक्तकं तन्मूलकं दोषहरं लघुसोष्णं नियच्छति गुल्मकासक्षयश्वास व्रणनेत्रगलामयान् स्वराग्निसादोदावर्त पीनसांश्च महत्पुनः रसे पाके च कटुकमुष्णवीर्यं त्रिदोषकृत् गुर्वभिष्यन्ति च स्निग्धसिद्धं तदपि वातजित् वातश्लेष्महरं शुष्कं सर्वम् आमन्तु दोषलं कटूष्णो वातकफः पिण्डालुः पित्तवर्धनः कुठेरशिग्रुसुरस सुमुखासुरिभूस्तृणं फणिज्जार्जकजम्बीरप्रभृतिग्राहिशालनं विदाहि कटुरूक्षोष्णं हृद्यन्दीपनरोचनं दृक्शुक्रकृमिहृत्तीक्ष्णं दोषोत्क्लेशकरं लघु हिध्माकासविषश्वास पार्श्वरुक्पूतिगन्धः सुरसः सुमुखो नातिविदाहि गरशोफः आर्द्रिका तिक्तमधुरा मूत्रला न च पित्तकृत् लशुनो भृशतीक्ष्णोष्णः कटुपाकरसः सरः हृद्यः केश्यो गुरुर्वृषः स्निग्धो रोचनदीपनः भग्नसन्धानकृद्बल्यो रक्तपित्तप्रदूषणः किलासकुष्ठगुल्मार्शो मेहकृमिकफानिलान्
सहिध्मा पीनसश्वास कासान् हन्ति रसायनम् पलाण्डुस्तद्गुणन्यूनः श्लेष्मलो नातिपित्तलः कफवातार्शसां पथ्यः स्वेदेभ्यवहृतौ तथा तीक्ष्णो गृञ्जनको ग्राही पित्तिनां हितकृन्नसः दीपनः सूरणो रुच्चः कफघ्नो विशदो लघुः विशेषादर्शसां पथ्यः भूकन्दस्त्वतिदोषलः पत्रे पुष्पे फले नाले कन्दे च गुरुताक्रमात् वराशाकेषु जीवन्ति सार्षपन्त्ववरं परम् इति शाकवर्गः।